नमो नमः। सादरं नमांसि। अहमस्मि जितेन्द्रः। अद्य किञ्चित् साहित्यशास्त्रीयं विषयम् आदाय वाक्यस्वरूपम् अभिधा शब्दशक्तिनिरूपणम् इति विषयम् आदाय अहं किञ्चित् चर्चां करोमि। भवतां समेषाम् अस्मिन् आभासीय मध्ये यूट्यूब मध्ये अभिनन्दनं स्वागतम्। यथा विषयः मया निरूपितः यत् वाक्यस्वरूपम् अभिधा शब्दशक्तिनिरूपणम् इति विषयम् उररीकृत्य किञ्चित् यथामतिं वच्मि चेत् वाक्यस्वरूपम् अर्थात् वाक्यं नाम किम् इत्याकाङ्क्षायां साहित्यदर्पणे सम्पूर्णेऽपि साहित्यदर्पणे नाम प्रथमे परिच्छेदे सर्वप्रथमं काव्यलक्षणम् उक्तं वाक्यं रसात्मकं काव्यं चेत् तद् लक्षणम् आदाय एव अत्र द्वितीये परिच्छेदे आचार्य विश्वनाथेन वाक्यस्वरूपं निरूपितं चेत् वाक्यं किं भवति नाम लक्षणविशिष्टे यद् वाक्यम् इति पदं प्रयुक्तं तस्य प्रयोजनं वा तस्य नाम निरूपणं द्वितीये परिच्छेदे आचार्य विश्वनाथेन कृतं चेत् वाक्यं किं भवति तदेव अत्र निरूपयति। वाक्यं स्यात् योग्यता काङ्क्षा सत्युक्तः पदोच्चयः। अर्थात् वाक्यं स्यात् वाक्यं भवति। किं वाक्यं भवति चेत् उच्यते आकाङ्क्षा योग्यता आसक्तिः इति एतत्त्रयम् अपि मिलित्वा एव वाक्यं भवति चेत् इति जिज्ञासायां पुनः अत्र प्रश्नः उदेति यत् का नाम आकाङ्क्षा, का नाम योग्यता, का नाम आसक्तिः चेत् तत्रैव प्रसंगे उच्यते नाम साहित्यदर्पणस्य द्वितीये परिच्छेदे निरूपितं वर्तते योग्यता अर्थात् पदार्थानां परस्पर संबंधे बाधा भावः इति योग्यता अर्थात् पदार्थानां पद नाम शब्दः अर्थानां पदानां अर्थः प्रत्येकं पदं किंचन अर्थविशिष्टम् एव भवति। अतः पदार्थानां परस्पर संबंधे बाधा भावः यदा भवति तदेव योग्यता इत्युच्यते। इदानीं प्रकाश्यते चेत् का नाम योग्यता यदि वयम् उदाहरणेन पश्यामः चेत् वह्निना सिञ्चति। अत्र उदाहरणं दत्तमस्ति अस्मिन् नाम ग्रन्थे एव वह्निना सिञ्चति इत्यपि वाक्यं स्यात् यदि परन्तु इति वह्निना सिञ्चति इति वाक्यं तु अस्ति परन्तु अत्र अस्मिन् वाक्ये योग्यता नास्ति। किमर्थं योग्यता नास्ति? वह्निना इति नाम पदेन वा उपकरणेन वह्निः नाम अग्निः तृतीयान्तं पदं वर्तते वह्निना सिञ्चति नाम वह्निविशिष्ट पदेन वा वह्नि अग्निना सेचनक्रिया चेत् अग्निना सेचनक्रिया भवितुं न शक्नोति। कारणम् अग्निना तु दाहक्रिया भवितुं शक्नोति। वह्निना दाहक्रिया भवितुं शक्नोति सेचनक्रिया भवितुं न शक्नोति। कारणम् अग्नौ तु दाहकता अस्ति सेचन क्रिया जले भवति परन्तु अत्र प्रयोगः नाम प्रदर्शितः वर्तते वह्निना सिञ्चति चेत् अत्र योग्यतायाः अभावः वर्तते। कारणं वह्नौ सेचन योग्यता नास्ति। अतएव अत्र
योग्यतायाः अभावः वर्तते अस्मिन् उदाहरणे। बह्निना सिञ्चति इत्युदाहरणे योग्यतायाः अभावः वर्तते। तदेव पुनः अग्रे नाम त्रयं विशिष्टं भवति वाक्यं चेत् आकांक्षा योग्यता आकांक्षा आसक्तिः चेत् इति योग्यता। पुनः उच्यते आकांक्षा चेत् का नाम आकांक्षा। आकांक्षायाः तत्रैव लक्षणं निरूप्यते। प्रतीतिपर्यवसानविरहः आकांक्षा स च श्रोतुर्जिज्ञासारूपः। अर्थात प्रतीतिः ज्ञानं पर्यवसानविरहः अर्थात यदा ज्ञानस्य समाप्तिः भवति एकः श्रोता भवति एकः नाम विषय प्रतिपादकः भवति। यदा उच्यते चेत् यः विशिष्टः छात्रः वा भवतु तथा च श्रोता वा भवतु सः शब्दं शृणोति तथा च अर्थम् अवगच्छति। तदेव नाम यदा क्रमशः शब्दः उच्यते यदा यदा सः शब्दं शृणोति चेत् तस्य मनसि एका जिज्ञासा ज्ञायते। इतः परं किं शब्दम्, इतः परं किं शब्दम्, इतः परं नाम अस्मात् पदात् कः शब्दः, अस्मात् पदात् कः शब्दः। सः श्रोतुः जिज्ञासा रूपः भवति आकांक्षा। निराकांक्षस्य वाक्यत्वे गौः अश्वः पुरुषो हस्ती इत्यादीनामपि वाक्यत्वं स्यात्। परञ्च यावत्पर्यन्तं नाम क्रियापदस्य प्रयोगः न क्रियते तावत्पर्यन्तम् आकांक्षायाः शान्तिः न भवति। नाम आकांक्षा भवत्येव। अतः गौः पुरुषः अश्वः हस्तिः छात्रः दिनेशः गणेशः विद्यालयः एते नाम एतानि पदानि सन्ति। परञ्च यावत्पर्यन्तं क्रियायाः प्रयोगः न क्रियते तावत्पर्यन्तम् आकांक्षायाः समाप्तिः न भवति। अत एव किमस्ति आकांक्षा प्रतीतिपर्यवसानविरहः स च श्रोतुः जिज्ञासारूपः भवति। अर्थात् सः नाम या आकांक्षा नाम भवति चेत् श्रोतुः जिज्ञासारूपः भवति। पुनः आसक्तिः चेत् आसक्तिः बुद्ध्यविच्छेदः आसक्तिः। बुद्धिविच्छेदेऽपि वाक्यत्वे इदानीम् उच्चारितस्य देवदत्तशब्दस्य दिनान्तरोच्चारितेन गच्छतीति पदेन संगतिः स्यात्। परञ्च यदि अस्य कः भावार्थः चेत् उच्यते इदानीम् आसक्तिः बुद्ध्यविच्छेदः, बुद्धेः अविच्छेदः आसक्तिः। नाम एकं पदम् अधुना प्रयुक्तं तथा च विरामं दत्वा अपरं पदं यदि 10 निमेषात् परम् उच्यते चेत् आसक्तिः न भवति। कारणम् अहं यथा छात्रः ग्रन्थं पठति इति वाक्यम् अहं प्रयोगं करोमि चेत् छात्रः एकं पदं प्रयुज्य 10 निमेषात् परम् अहं पुनः वदामि ग्रन्थं, पुनः 10 निमेषात् परं वदामि पठति चेत् इति त्रितयेन शब्देन एकं यद् वाक्यं भवति चेत् तस्य आसक्तिः न भवति। नाम यः श्रोता अस्ति सः विलम्बेनोच्चारितेन पदेन तस्य जिज्ञासायाः शान्तिः न भवति तथा च वाक्यार्थबोधः न भवति। अत एव वाक्यार्थबोधे एतत्त्रयमपि यथा योग्यता आकांक्षा आसक्तिः इति त्रितयमपि समानं भवेत् तदा एव वाक्यार्थबोधः जायते। यावत्पर्यन्तं त्रयाणामपि समानता न भविष्यति तावत्पर्यन्तं वाक्यार्थबोधः न भवति। अत एव एतत् त्रितयमपि अपेक्षते। पुनः उच्यते इति वाक्यं चेत् इदानीं किं वाक्यं भवति, अस्माभिः किं किं दृष्टं चेत्
योग्यता आकांक्षा आसक्तिः इति तृतीयमपि वाक्यं भवति। अत्रैव उक्तं तंत्रवार्तिके एकं कारिकाम् उक्त्वा उपसंहरामि चेत् स्वार्थबोधसमाप्तानामङ्गाङ्गित्वव्यपेक्षया वाक्यानामेकवाक्यत्वं पुनः संहत्य जायते चेत् इति अत्र तंत्रवार्तिके उक्तमस्ति वाक्यस्य कथं स्वरूपं भवति तथा च स्वार्थबोधसमाप्तानाम् अङ्गाङ्गित्वव्यपेक्षया एतत् संपूर्णं मिलित्वैव नाम योग्यता आकांक्षा आसक्तिः यदि एतत् तृतीयं भवति तदा एव एते नाम एकम् एकं पदं वाक्यं भवति, वाक्यमेव अर्थरूपेण परिणमति। तदा एव यः सम्मुखे उपविष्टः श्रोता अस्ति तथा च छात्रः अस्ति सः अर्थं सम्यक्तया अवगन्तुं शक्नोति इति वाक्यं भवति। वाक्यस्वरूपे इति एवम् उक्तमस्ति। तथा च वाक्यं द्विधा भवति, वाक्यं तथा च महावाक्यं। वाक्यम् उक्तमेव महावाक्यम् इति वाक्योच्चयो महावाक्यं, वाक्यानां समूहः एव महावाक्यं भवति। तथा च वाक्यस्य उदाहरणं यदि वदामश्चेत् शून्यं वासगृहं विलोक्य शयनादुत्थाय किञ्चिच्छनैः इत्यादीनि उदाहरणानि बहूनि प्रतिपादितानि सन्ति। तथा च भर्तृहरिनीतिशतके यानि यानि पद्यानि सन्ति प्रत्येकमपि पद्यम् एकमेकं विशिष्टम् उदाहरणं वर्तते, तद् वाक्यान्तर्गतमेव उदाहरणं भवितुं शक्नोति। तथा च यथा महावाक्ये किं भविष्यति चेत् रघुवंशमस्ति, शिशुपालवधमस्ति, नैषधीयमस्ति इत्येतानि महाकाव्यानि यानि वर्तन्ते तानि महावाक्ये अन्तर्भवन्ति इति। एवं वाक्यस्वरूपं सामान्यतया वाक्यस्वरूपं वयं ज्ञातुं शक्नुमः इति। वाक्यस्वरूपस्य निरूपणं यत्किञ्चित् मम बुद्धौ आसीत् चेत् अहं कृतवान् चेत् अत्रैव उपसंहरामि। नमो नमः, धन्यवादः। वन्दे संस्कृतमातरं। जयतु संस्कृतं, जयतु भारतं। धन्यवादः।